वासुदेवाय। अध दशमोऽध्यायः। विदुर उवाच अन्तर्हिते भगवति ब्रह्मा लोकपितामहः प्रजाससर्जः कदिधा दैहिकीर्मानसीर्विभुः। ये च मेन् भगवन् पृष्टात् त्वयर्था बहुवित्तमा तान् वदस्वानुपूर्व्येण छिन्दिन्नः सर्वसंशयान्। सूत उवाच एवं संचोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतप्रत्याहतान् प्रश्नान् हृदि स्थानद भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तदा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाह भगवानजः तद्विलोक्यब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्रश्च तत्काल कृतवीर्येण कंविदं तपसा हेधमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो नृपाद्वायुं सहाम्बसा तद्विलोक्य वियद्वापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राक्लीनान् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्म चोदितः एकं व्यभाक्षी दुरुता त्रिधा भाव्यं द्विसप्तदा एतावान् जीवलोकस्य संस्थाभेदसमाहृतः धर्मस्य ह्यनिमित्यस्य विपाकः परमेष्टसौ। विदुर उवाच यदा दब्बहुरूपस्य हरेद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयन प्रभो। मैत्रेय उवाच गुणव्यधिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानम् आत्मानं लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेनाव्यक्तमूर्तिना यथेदानीं तदाग्रे च पश्चादप्येदीदृशं सर्गो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविध प्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वकमो यत्र द्रव्यज्ञानक्रियोदयः भूतः सर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पञ्चमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यत्त्वद्बुद्धिकृतप्रभो षडिमे प्राकृता सर्गा वैकृतानपि मे शृणु रजो बाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्तुषां च यः वनस्पत्योषधिलक्तात्वक् सारावीरुधो द्रुमाः उत्स्रोतः अन्तर्स्पर्शाविशेषिणः तिरश्चामष्टमः सर्गो अष्टाविंशद्विदो मतः अविदो भूरितमसो क्राणज्ञाह्यद्यवृद्वेदिनः गौरजो महिषः कृष्ण सूकरो गवयोरुरुः द्विषफापशलवेश्ने अविरुष्टश्चतस्तमां करोषोऽश्वदरो गौर शरभश्च मरीतदा एते चैकशफा शक्तः शृणु पञ्जनकान् पशून् श्वासृगालो वृको व्याक्रो मार्जारशशङ्गलकौ सिंहकपिर्जगत्कुर्मो गोधा च मकरादयः कङ्गगृद्रवडश्येन भासभल्लूकबर्हिणः हंससारसचक्राह्व काकोलुकादयः खगाः अर्वाक्स्तोत्रस्तु नवमः क्षत्तरेगविदो नृणां रजोदिगा कर्मपरा दुःखे च सुगमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तमा वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो
विबुधा पितरुसरः गन्धर्वाप्सरः ससिद्धा यक्षत्रक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याद्राकिन्नरादयः दशैते विदुराख्यादा सा सर्गास्ते विश्वसृक्कृताः अदपरं प्रवक्ष्यामि वंशान्मन्वन्तराणि च एवं रजप्लुतस्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय।